हस्ती, काकस्य पिपासा हस्ती, काकः तत्र पश्यति जलं नास्ति, कुत्रापि जलं नास्ति, काकः वनं गच्छति, तत्र एकं घटं पश्यति, काकः चिन्तयति, घटे किञ्चित् जलमस्ति, वदति अहं कहं कथं जलं पिबामि, काकः चिन्तयति, काकः एकम् उपायं करोति, काकः शिलाखण्डं स्वीकृत्य घटे स्थापयति, पुनः शिलाखण्डं स्वीकृत्य घटे स्थापयति, जलम् उपरि आगच्छति, काका पिबति, सन्तोषेण गच्छ वनं गच्छति।